हरिः ओं नमस्कारः। आरो सूर्य श्रोतॄणां स्वागतमस्ति। वयम् एतावत्पर्यन्तं श्री अरविन्दः कः इति तस्य जीवनविषये यत्किञ्चित् परिचयरूपेण ज्ञातवन्तः। तदा एव वयं चिन्तितवन्तः तस्य योगः इत्युक्ते कः, तस्य विषयः तत्र ज्ञातव्यः अस्ति इति चिन्तितमासीत्। अतः दैवात् वयमिदानीं श्री अरविन्देन रचितं श्रीमाता, आङ्ग्लभाषायां दि मदर् इति यदस्ति तद्विषये वयं ज्ञातुं प्रयत्नं कुर्मः। एतद्विषये किञ्चित् अद्य तु केवलं तस्य लघुपुस्तकस्य परिचयं कृत्वा अग्रे गच्छामः। श्री अरविन्दस्य लघुरचनासु एतत् श्रीमाता इति पुस्तकं सर्वाधिकं पठ्यते। इत्युक्ते अधिकतया एतत् पठन्तः सन्ति जनाः। अत्यन्तं लघुपुस्तकमस्ति एतत्। अस्य आरम्भिकेषु अध्यायेषु श्री अरविन्देन स्वयोगसाधनायाः मूलभूतानि तत्त्वानि वर्णितवान्। तस्य योगस्य मूलमेव अस्मिन् श्री अरविन्दः वर्णितवान्। धनं कार्यं, मनी अण्ड् वर्क्, एतद्द्वयमपि उद्दिश्य अस्माकं मनोभावः कः स्यात् इत्यपि तेन आलोचितम्। इत्युक्ते एतद्द्वयोः विषये अस्माकं चिन्तनं कथं भवेत् इत्यपि श्री अरविन्देन अत्र उल्लिखितम्। अन्तिमे अध्याये दिव्यजनन्याः स्वरूपं शक्तिं च वर्णयित्वा श्रीमाता एव अस्माकं योगसाधनायाः अधीश्वरी इति प्रतिपादितम्। अत्र अन्तिम अध्याये श्रीमातुः स्वरूपं सम्पूर्णम् अत्र दर्शितवान् इति। यद्यपि एतस्य अद्यतन मम एतस्य कथनस्य मूलं तु श्रीमाता इति संस्कृतकार्यालयः श्री अरविन्दाश्रमः पुदुच्चेरीतः मुद्रितम् एतत् पुस्तकम् अहम् आधारं स्वीकृत्य तदाधारेण मम सरलसंस्कृतेन तस्य विवरणं प्रचलति, तस्य वर्णनं प्रचलति। एतस्य वस्तु तत्र दि मदर् इति आङ्ग्लपुस्तकस्य अनुवादं तु जगन्नाथवेदालङ्कारः नरेन्द्रः इति महोदयौ एतद्द्वयमपि एतस्य अनुवादं कृतवन्तौ। अतः प्रथमं ताभ्यामपि नमः इति, यतः साधनमेकं लब्धम् इति आनन्देन अहम् एतद् आधारं स्वीकृत्य सरलसंस्कृतेन वदन्ती अस्मि। अपि च अग्रे एतेन सह तेलुगु अपि भविष्यति। अत्र अन्तिम अध्यायम् इति उक्तवन्तः इति कारणात् कति अध्यायाः सन्ति इत्युक्ते 6 अध्यायाः सन्ति। प्रथम अध्याये दिव्यकार्यविषये सर्वमपि मूलं तु साधनमेव, अतः दिव्यव्यवहारः इति। द्वितीये भगवतः अस्तित्वं कुत्र कुत्र भवति इति अस्माभिः ज्ञातव्यमिति। तृतीयं दैवकवचः अस्माकं तत्र शील्ड् रूपेण
तत्र कथं भवति किं भवति इति, चतुर्थं धनस्य विषये, पञ्चमं तत्र ट्रू वर्कर् इति वा अथवा यथार्थसाधकः कः, कीदृशः कः भवति इति, अन्तिमं यथा पूर्वमुक्तं तथा चतस्रः शक्तयः इति विषयाः। एतत् स्वीकृत्य वयम् अग्रे पठामः।